इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य हरियाणायाः गुरुग्रामात् विभिन्नराज्याणां कृते प्रायः 1,00,00,000,000 व्ययेन समस्त-द्वादशाधिकैकशतं यावत् राष्ट्रिय-राजमार्गपरियोजनानाम् उद्घाटनं शिलान्यासं च विहितम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना दिल्ल्यां सशक्त नारी विकसित भारत कार्यक्रमे भागं भजितम्। अस्मिन् अवसरे तेन विश्वसितं यत् देशस्य महिलाः एकविंशतिशताब्द्याः भारतस्य प्रौद्योगिकीक्रान्त्याः नेतृत्वं करिष्यन्ति। उच्चन्यायालयेन भारतीय स्टेट् बैंक इत्यस्य कृते श्वः कार्यकालावसानपर्यन्तं निर्वाचनबन्धनानां विवरणं निर्वाचनायोगाय प्रदातुं निर्देशो दत्तः। होपनहाइमर चलच्चित्रेण सिलियन मर्फी इत्यस्य कृते सर्वश्रेष्ठ अभिनेतुः सहैव क्रिस्टोफर नोलन इत्यस्य कृते सर्वश्रेष्ठ निर्देशकं समेत्य 7 पुरस्काराः विजिताः। अपि च महिला प्रीमियर लीग इति क्रिकेट प्रतिस्पर्धायाम् अद्य दिल्ल्याः अरुण जेटली क्रीडाङ्गणे गुजरात जॉयंट्स इत्यस्य दलस्य प्रतिस्पर्धा यूपी वॉरियर्स दलेन साकं भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य हरियाणायाः गुरुग्रामात् विभिन्नराज्याणां कृते प्रायः 1,00,00,000,000 व्ययेन समस्त-द्वादशाधिकैकशतं यावत् राष्ट्रिय-राजमार्गपरियोजनानाम् उद्घाटनं शिलान्यासं च विहितम्। एताः परियोजनाः देशस्य सामाजिकार्थिकविकासे सहयोगं प्रदास्यन्ति। प्रधानमन्त्रिणा 8 मार्गात्मकस्य द्वारका एक्सप्रेसवे इत्यस्य 29 किलोमीटर परिमितस्य हरियाणा खण्डस्य अपि उद्घाटनं विहितम्। मार्गस्यास्य निर्माणं प्रायः 1,40 कोटिरूप्यकाणां व्ययेन कृतमस्ति। अस्य मार्गस्य निर्माणेन दिल्ली-गुरुग्राम सम्पर्कमार्गेण इन्दिरागान्धी अन्ताराष्ट्रिय विमानस्थानकं यावत् प्राप्तुं सरलं भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् कोऽपि देशः महिलाशक्तेः गौरवं वर्धयित्वा अपि च तेषां कृते नवावसरान् सृजयित्वैव अग्रे गन्तुं शक्नोति। श्रीमोदिना अद्य नवदिल्ल्यां सशक्त नारी विकसित भारत कार्यक्रमं सम्बोधयता इदमुक्तम्। कार्यक्रमावधौ प्रधानमन्त्रिणा 1,000 यावत् ड्रोन इति यन्त्राणां भगिनीषु वितरणं कृतम्। श्रीमोदिना उक्तं यत् देशोऽयं विभिन्नक्षेत्रेषु भारतस्य नारीशक्तेः उपलब्धतासु गौरवान्वितो वर्तते। तेनोदीरितं यत् सर्वकारस्य विभिन्नयोजनाभिः 1 कोटितोऽप्यधिकाः महिलाः लखपति दीदीति सञ्जाताः। प्रधानमन्त्रिणा मोदिना उक्तं यत् 24,2000 तमे वर्षे सत्ताप्राप्तेः अनन्तरं नैकाः योजनाः महिलाभ्यः आनीताः, अपि च तेषां सफलतया शुभारम्भोऽपि जातम्। तेन विश्वसितं यत् देशस्य महिलाः एकविंशतिशताब्द्याः भारतस्य प्रौद्योगिकक्रान्त्याः नेतृत्वं करिष्यन्ति। प्रधानमन्त्रिणा उक्तं यत् आगामि वर्षेषु ड्रोन इति प्रौद्योगिक्याः देशे विस्तारं भविष्यति। देशे नमो ड्रोन भगिनी प्रति अनेकावसराः आगच्छन्ति। श्रीमोदिना प्रोदीरितं यत् देशे स्वयं सहायतादलैः महिलाशक्तीकरणस्य दिशि नूतन ऐतिह्यं विरचितम्। अवसरेऽस्मिन् श्रीमोदिना दीनदयाल अन्त्योदय योजनाः, राष्ट्रिय ग्रामीण आजीविका मिशन इत्यनयोः सहयोगेन याभिः भगिनीभिः सफलता प्राप्ताः ताः सम्मानिताः। एताभिः योजनाभिः स्वयं सहायता समूह सदस्येभ्यः प्रोत्साहनं समर्थनं चापि प्रदीयते। प्रधानमन्त्रिणा प्रत्येकजनपदेषु बैंक सम्पर्क शिबिराणां माध्यमेन स्वयं सहायता समूहेभ्यः 8,000 कोटिरूप्यकाणां ऋणमपि प्रदत्तम्। भारतीय स्टेट बैंक इत्यस्य समय विस्तार सम्बद्ध अनुमोदनम् अस्वीकुर्वता श्वः कार्यकालावसानपर्यन्तं निर्वाचनबन्धनानां विवरणं निर्वाचनायोगाय प्रदातुं निर्देशो दत्तः। मुख्यन्यायाधीशस्य DY चन्द्रचूडस्य नेतृत्वे 5 सदस्यात्मकपीठिकया निर्वाचनायोगाय निर्दिष्टं यत् सः फरवरी-मार्च मासस्य 15 दिनाङ्के सायं 5 वादनपर्यन्तं बैंकेन प्रकाशित विवरणं स्वीयाधिकारिक सञ्जालस्थले प्रकाशयतु। SBI इत्यनेन समयविस्ताराय सर्वोच्चन्यायालयस्य समीपे गतः आसीत्, येन जून मासस्य 30 दिनाङ्कं यावत्
विवरणं प्रकाशयितुं शक्यते स्म। सर्वोच्चन्यायालयेन फरवरी मासस्य 15 दिनाङ्के निर्वाचनबन्धनयोजनाम् अस्वीकृतम्, अपि च निर्वाचनायोगाय निर्दिष्टं यत् सः मार्च 13 दिनाङ्कं यावत् दानस्य विवरणं सामाजिकं करोतु इति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रॉबर्ट् ओपनहाइमर इत्येतस्य जीवनम् अधिकृत्य निर्मितेन ओपनहाइमर चलच्चित्रेण कैलिफोर्नियायाः लॉस एञ्जलिस स्थले 96तम ऑस्कर पुरस्कारेण सर्वश्रेष्ठ विजयत्वम् अवाप्तम्। अनेन चलच्चित्रेण सर्वश्रेष्ठचलच्चित्रं, सर्वश्रेष्ठ अभिनेता इत्येतौ समेत्य आहत्य 7 पुरस्काराः विजिताः। किलियन मर्फी इत्यमुना एतदर्थं सर्वश्रेष्ठ अभिनेतुः पुरस्कारः विजितः। परमाणुविस्फोटस्य जनकस्य ओपनहाइमर इत्यस्य जीवनम् अधिकृत्य इदं चलच्चित्रं क्रिस्टोफर नोलान इत्यमुना विनिर्मितम्। अस्य चलच्चित्रस्य नामाङ्कनं 13 श्रेणीषु विहितम् आसीत्। एतस्मै चलच्चित्रार्थं रॉबर्ट डाउनी जूनियर इत्यमुना सर्वश्रेष्ठ सहायकाभिनेतुः सहैव क्रिस्टोफर नोलान इत्यमुना सर्वश्रेष्ठ निर्देशकस्य पुरस्कारः सम्प्राप्तः। ऑस्कर समारोहे एम्मा स्टोन इत्यस्यै पुअर थिंग्स चलच्चित्रे स्वीय भूमिकार्थं सर्वश्रेष्ठ अभिनेत्र्याः पुरस्कारः द वाइन जॉय रेंडोल्फ इत्यनया सम्प्राप्तः। ऑस्कर पुरस्कार समारोहावधौ भारतीय कला निर्देशकाय नितिन चन्द्रकान्त देसाई इत्यस्मै श्रद्धाञ्जलिः समर्पितः। तस्य निधनं 23-2000 अगस्त मासस्य 2 दिनाङ्के समजायत्। राष्ट्रपति द्रौपदी मुर्मू अद्य मॉरिशस देशस्य राष्ट्रिय दिवस समारोहे मुख्यातिथिरूपेण सम्मिलितुं मॉरिशस देशे सम्प्राप्तवती। राजधान्यां पोर्ट लुइस इत्यत्र राष्ट्रपत्युः औपचारिक स्वागतं जातम्। मॉरिशस देशस्य प्रधानमन्त्रिणा प्रविन्द्र जुगनैथेन अन्यैः गणमान्यैः च सर शिवसागर रामगुलाम अन्ताराष्ट्रिय विमानस्थानके राष्ट्रपत्युः मुर्मू वर्यायाः स्वागतं कृतवन्तः। अस्माकं वार्ताहरेण ख्यापितं यत् मॉरिशस देशस्य स्वीय आधिकारिकयात्रायाः प्रथमे दिने राष्ट्रपति इत्यनया द्रौपदी मुर्मू वर्यया मॉरिशस देशस्य राष्ट्रपत्युः पृथ्वीराज सिंह रूपनस्य आधिकारिक आवासे स्टेट हाउस इत्यत्र द्विपक्षीय उपवेशनं विधास्यते। इंडोनेशियायाः सुमात्रा द्वीपे जलाप्लवेन मृतकानां संख्या समेह 26 अभवत्। अकस्मात् आगतेन जलाप्लवेन भूस्खलनेन च अस्मिन् क्षेत्रे महती क्षतिः समभवत्। पश्चिमे सुमात्रा प्रान्ते गुरुवासरे वर्षाकारणात् नद्यां जलप्रवाहः तीव्रः सञ्जातः। अनेन कारणेन 9 जनपदेषु सहैव केषुचित् नगरेषु च जलाप्लवः समागतः। आपत्प्रबन्धन अभिकरणेन कथितं यत् प्रभावितक्षेत्रेषु विद्युद्भावेन, सेतूनां क्षतिग्रस्तेन सहैव मार्गावरोधेन च सुरक्षाकार्येषु बाधा सञ्जायते। भारत ऋतुविज्ञान विभागेन अद्यारभ्य गुरुवासरं यावत् पश्चिम हिमालयीय क्षेत्रं न्यूनतात् मध्यम पर्यन्तं वर्षा हिमपातश्च संभावितः। जम्मूकश्मीर, लद्दाख, मुजफ्फराबाद, हिमाचल प्रदेश, उत्तराखण्डेषु लघुतः मध्यम वृष्टेः, हिमपातस्य च संभावना वर्तते। महिला प्रीमियर लीग इति क्रिकेट प्रतिस्पर्धायाम् अद्य दिल्ल्याः अरुण जेटली क्रीडाङ्गणे गुजरात जॉयंट्स दलस्य प्रतिस्पर्धा यूपी वॉरियर्स दलेन साकं भविष्यति। प्रतिस्पर्धायाः प्रसारणं 7:30 भविष्यति। गतरात्रौ दिल्ल्यां जातायां स्पर्धायां दिल्ली कैपिटल्स दलेन हर्षातिरेकपद्धत्या रॉयल्स चैलेंजर्स बेंगलुरु इत्येतं दलम् 1 अङ्केन पराजितम्। इति वार्ताः।